नमस्कार, आपका फिर से स्वागत है हमारे चैनल के अंदर। और आज नवरात्रि का पांचवा दिन है। आज का दिन माता स्कंद माता का दिन होता है। आज के दिन माँ अपने भक्तों पर पुत्र की तरह स्नेह लुटाती हैं और माता की पूजा करने से घर के अंदर जितनी भी नकारात्मक शक्तियाँ होती हैं उन सबका नाश होता है। तो आज उनका ही एक बहुत प्रभावशाली मंत्र आपके लिए लेकर आए हैं, तो इस मंत्र को पूरा अवश्य सुने। चलिए शुरू करते हैं आज का मंत्र। ओम सिंहासन नित्यं पद्माश्रेष्ठ कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रित कर दिया सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ओम सिंहासन नित्यं पद्माश्रेष्ठकरद्य सुप्तास्तु सदा देवी स्कन्दमाता यशस्विनी। ॐ सिंहासनगतनित्यं पद्माश्रितकरद्य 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 सुप्तास्तु सदा देवी स्कन्दमाता यशस्विनी। ॐ सिंहासनगतनित्यं। पद्माश्रितकरद्वय सुप्तास्तु सदा देवी स्कन्दमाता यशस्विनी। ॐ सिंहासनगतनित्यं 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 पद्माश्रितकरद्वय सुप्तास्तु सदा देवी स्कन्दमाता यशस्विनी। ॐ सिंहासनगतनित्यं। पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं। पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। ॐ सिंहासनगत नित्यं पद्माश्रित कर दिया। सुप्तास्तु सदा देवी स्कंदमाता यशस्विनी। जय माता दी। तो यही थी आज का मंत्र। आशा करता हूँ आपको हमारी वीडियो अच्छी लगी हो। वीडियो अच्छी लगी हो तो हमारे चैनल को सब्सक्राइब और लाइक करना ना भूलें। मिलते हैं अपनी और ऐसी वीडियो के अंदर। जय माता दी।